श्रीराम राम रामे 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 मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामे रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवराननमो नमैति ब्रह्मोवाच सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणो नमैति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र वासो सत्करः तत्र श्रीविजयो भूतिर्भवानी निर्मनिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे आर्ताविषण्णाः सुखदाश्च वीराः पुरेष्टव्याधिषु वर्तमानाः सर्वेभ्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति मनसेन्द्रियैर्वाक्चात्मना वा प्रकृते स्वभावात् करोमि यज्जत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणं निनामुखे महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भगवद्वेषिणीं नमोऽस्तु ते व्यासविशालबुद्धे मुल्लारविन्दायतपत्रनेत्रं येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयं प्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। हरिः शल्यग्राहवती रूपेण वहनी कन्नेन वेलाकुला अश्वत्थामपि कर्णघोरमकरादुर्योधनावती सोत्तेना खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थतन्तोद्घटम् नानाक्षानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरहः मे पीयमानं मुदा भूयात् भारतमग्रजं कलिबलं प्रध्वंसिनः श्रेयसे मोकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे यं ब्रह्मा वरुणेन्द्ररुद्रवरुणस्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः देवाय तस्मै नमः। अथ श्रीमद्भगवद्गीता एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं पुष्यमच्छात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां सुतौ विस्तरशो मया त्वत्तः कमलपत्राक्षमपि चाप्ययम् एवमेतद्यथार्थत्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तमा मन्यसे चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृति
अस्यादित्यात्मसुपुत्रानश्विनो मन्नस्तथा बहून्यदृष्टरूपाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे प्रागेश यच्चान्यद् द्रष्टुमिच्छसि ततो मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुर्पश्य मे योगमैश्वरम् सञ्जय उवाच एवं तावतो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकभक्तनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोच्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासतु सा स्यात् भासस्तस्य महात्मनः तत्रैकः सम्यग्कृत्स्नं प्रविबद्धमनेकथा देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमाधनं जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गः ब्रह्माण्डमीशं कमलासनस्थं ऋषींश्च सर्वाग्रगांश्च दिव्याम् अनेकबाहूधरवक्त्रनेत्रं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं चातेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां पुण्यरीक्षं समन्तात् दीप्तानलार्कच्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यमनन्तवाकुताशवक्रं स्वतेजसा विश्वमिदं तपन्तं जावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः अश्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा सुरसर्गा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्यां विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महन्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहूदरं बहुदंश्चाकराळं सृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विद्यामि शमं च विष्णो दंश्चाकराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमे च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मद्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंश्चाकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु संदृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोन्वेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीरा विशन्ति वक्त्राण्यपि विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतन्ता विशन्ति नाशाय समुद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समुद्धवेगाः देदीयसे ग्रसमानः समन्तात् लोकान् समुद्रान् वदनैज्ज्वलद्भिः तेजोभिरापूज्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो
आख्यादिवेको भवानुग्ररूपो नमोऽस्तुते देववरं प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षेमं प्रबुद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः पञ्चनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् स्वराज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा ज्ञानपि योधवीरान् मया हतांस्त्वं जिहिमाव्यधिष्ठ युध्यस्वजेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानमुदिरीति नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतं प्रणम्य स्थाने ऋषिकेश तव प्रगीर्य जगत्प्रपृश्यच्च नुरज्यते च रक्षांसि पीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन न मेरन्महात्मन् यदीयसे ब्रह्मणोऽप्यादिगन्ते अनन्तदेवेश जगन्निवास सदसत्तत्परं यदु त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेदासि वेद्यं च परं च धाम त्वया गतं विश्वमनन्तरूपं वायुर्यमुग्निर्वरुणस्य शान्तः प्रजापतिस्त्वं प्रपितामहश्च नमस्ते सहस्रकृत्वः पुनश्च भूयो नमो नमस्ते नमः पुरस्तादः नमोऽस्तु ते सर्वत एव सर्वम् अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापः सार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समर्थं तत्क्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्यक्षिदितः कुतोऽन्यो लोकत्रयेऽप्य प्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सक्षुः प्रियः प्रियायाः हसदेव सोढुम् अदृष्टपूर्वं कृष्णोऽस्मि तदेव वेदस्य प्रसीदते वासुदेवस्तुत्वासकं रूपं दर्शयामास भूयः भूत्वासुरः सौम्यवपुर्महात्मा इत्यर्जुनं वासुदेवस्तथोक्त्वा सुतं रूपं दर्शयामास भूयः
आश्वासयामास च भेदमेनं भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतां प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाभ्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेच्छया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या अनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्म कृन्मत्परमो मद्भक्तः सर्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सन्दर्शनयोगो नाम एकादशोऽध्यायः। हरये नमः। अथ द्वादशोऽध्यायः श्रीभगवद्भक्तियोगः। भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां ते योगविद्तमाः। हरिः ओम् तत्सत्। धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु विश्वस्य कल्याणमस्तु विश्वस्य कल्याणमस्तु गवां संरक्षणोस्तु गवां संरक्षणोस्तु गवां संरक्षणोस्तु। हर नमः पार्वतीपतये हर हर